अद्य वयं सन्मीम् अकादमी अस्य प्राङ्गणे संस्कृतसप्ताहस्य आरम्भं करिष्यामः। संस्कृत देवभाषा वर्तते। संस्कृत सर्वेषां भारतीयभाषाणां जननी अपि अस्ति। सम्प्रति वैज्ञानिकयुगे अपि संस्कृतभाषायां महत्त्वम् अस्ति। अस्य कार्यक्रमस्य शुभारम्भं गणेशवन्दनया करिष्यामः। संस्कृतस्य दिव्यं भवनं भवेत् इति उद्घोषं करोति इदं मधुरम्। आकांक्षाम् अनुरुध्यते। दक्षिणहस्तम् उत्थाय शपथाय सज्जीभवन्तु। भारतः अस्माकं देशः। सर्वे भारतीयाः अस्माकं भ्रातृ भगिनीश्च। भवास्मि प्रेमा भारते अहम् अस्मि गौरवान्वितः भारतस्य समृद्ध परम्पराय तथा च विविधताय सर्वदा अहं तस्य संरक्षणे योग्या भवेयम्। अहम् अस्मि श्रद्धान्वितः अस्माकं पितरौ अध्यापकानां तथा च वरिष्ठानाम् एतेभ्यः सदा समानं करिष्ये। अहं देशस्य तथा च
नवम्यां कक्षायाम् अध्ययने जागृति अस्ति। अथ समाचारः वाराणस्यां गङ्गाप्रतीक्षणं वर्तते। येन नगरे जलप्लावनस्य स्थितिः आशङ्क्यते। नागरिकाः जलप्लावनात् रक्षितुं संसूचिताः। भारत-नेपाल देशयोः सम्बन्धः अतीव मधुरो भविता। प्रधानमन्त्रिणा मोदी महाभागेन एतदर्थं भूयात् प्रयासः विधीयते। काशीक्षेत्रे नागरिकाः स्वनिर्भराः वर्धिष्यन्ते। अस्माकं नगरे विद्युत् व्यवस्था साधु भविता इति वार्ता। अतएव तदानीं संस्कृत साहित्य ग्रन्थाः लिखिताः अभूवन्। वेदाः, पुराणानि, इतिहासः, महाभारतं च संस्कृत भाषायाम् एव लिखितानि सन्ति। इयम् अत्यन्त प्राचीन भाषा देववाणी इति उच्यते। संस्कृत भाषायां व्याकरणम् अतीव वैज्ञानिकम् अस्ति। संस्कृत भाषायाः अध्ययनेन मनुष्यः नैतिक आध्यात्मिक रूपेण एषा गङ्गा प्रदूषणम् अस्माकं महती समस्या अस्ति। अस्मिन् समये गङ्गारक्षणं वृक्षः मनुष्याणां जीवनं वृक्षाणां विना असम्भवम्। अतः प्रकृतिसंरक्षणाय वयं सङ्कल्पबद्धाः स्मः। प्रदूषणं विश्वस्य महती समस्या। संस्कृतदिवसस्य उपलक्ष्ये अस्माकं विद्यालये छात्राः पर्यावरणसंरक्षणाय सङ्कल्पम् अकुर्वन्। अहम् अवन्तिका, अहं नदी अस्मि। अहम् आकाङ्क्षा, अहं पलक, अहं शुभांगी, अहं प्रबुद्धा, अहं वृक्ष। अहं पलक, अहम् अष्टायां कक्षायां पठामि। प्रकृतिविषादः। उष्मणा पीडितो अस्मि। एकतः प्रचण्ड आतपकालः, अन्यतस्य विद्युद्भावः। अये शुभांगी अपि एव आयाति। यस्य धर्मोष्मणा व्याकुलः। अहम् अपि तथैव। आगच्छ, नदीतीरं गच्छावः। आनन्दप्रदोऽयं जलविहारः। आम्, वयस्य सत्यम् उक्तं भवता। शीतले अस्मि, जले मन्देन समीरेण च मया प्रसीदति। कीदृशं शोभनं दृश्यं। मत्स्याः सर्षि क्रीडन्ति, मण्डूकाः स्थितः प्लवन्ते। तटे समेताः कुर्माः जनानां समुद्रात् भीताः सरं प्रविशन्ति। खादे कीदृशं मम जीवनं जातम्। नद्याः स्वरः इव प्रतीयते। ममापि च जीवनम् अत्यन्तं कष्टप्रदं जातम्। वृक्षस्य इव स्वरः श्रूयते। का तव समस्या। मम आनन्द तीरे आनन्द उच्चस्थ। गगनस्य सह वार्ता करोषि, मां पश्य। जना रासायनिके अवकरे मम जलं दुष्यन्ति। मकरा जलपत्रा सन्तसूत्रा सन्ति। आं तव कथनं तु सत्यमेव, परं मम यथा त्वतोऽपि अधिका। त्वं प्रवहन्ती जीविता तु असि, परं मम निरन्तरकर्तनेन अस्माकं समूलनाशः एवं क्रियते। नदीवृक्षादयः प्रकृतेः उपहाराः, किन्तु अस्माभिः एते कीदृशं दशां प्रापिताः। आम्, पश्य, एते वृक्षाः सर्वेभ्यः फलानि अर्पयन्ति। एषा नदी अपि अस्मिन् आतपे अस्मान् स्वशीतलेन जलेन आनन्दयति। अहम् अनुभवामि यत् केन प्रकारेण वृक्षकर्तानां जलप्रदूषणं च अवरोधनीये। अयमेव अस्माकं सङ्कल्पः स्यात्। साधु, मिलित्वा एतदर्थं जनजागरणाय यत्नं करिष्यामः। देशस्य रक्षाम् अहं करिष्ये। स्टीफन, तव अपि रक्षाबन्धनं करोमि। अस्माकं देशस्य अतिमहत्त्वपूर्णः पर्वः अस्ति। अस्मिन् पर्वे भ्रातृभगिन्यश्च परस्परप्रेमसौहार्दभावं प्रदर्शयति। अस्मिन् पर्वे भगिन्याः स्वभ्रातॄणां रक्षासूत्रं बन्धनं करं बद्ध्वा स्वरक्षां प्रति आश्वासनं प्राप्नुवन्ति।
संस्कृत सप्ताहस्य अंतर्गते कक्षा 9 कक्षा 10 अस्याः छात्रैः युवा संसदस्य आयोजनं मल्टीमीडिया कक्षे अभवत्। आयोजनस्य अंतर्गते संस्कृतभाषायाः महत्ता, वर्तमानसन्दर्भे अस्य उपयोगिता अस्मिन् विषये विचारविमर्शः अभवत्। छात्रछात्राणां मध्ये संस्कृतभाषायाः उन्नतिविषये विचारः संवादस्य माध्यमेन अव्यक्तः। जयस्वाल अस्ति। अहं दशमकक्षायां पठामि। संस्कृतमस्ति जननी सर्वासां भाषाणां। संस्कृतस्य साहित्यम् अति सुविशालं सारगर्भितं च अस्ति। जीवनस्य सर्वे अपि प्रश्नाः संस्कृतसाहित्ये समाहिताः भविष्यन्ति। प्राचीनकाले संस्कृतस्य प्रचारः सर्वत्र आसीत्, अत एव तदानीं संस्कृतसाहित्यग्रन्थाः लिखिताः अभूवन्। वेदाः, पुराणानि, इतिहासः, भारतं च संस्कृतभाषायाम् एव लिखितानि सन्ति। इयम् अत्यन्तप्राचीना भाषा देववाणी इति उच्यते। संस्कृतभाषायां व्याकरणम् अतीव वैज्ञानिकम् अस्ति। संस्कृतभाषायाः अध्ययनेन मनुष्याः नैतिक आध्यात्मिक रूपेण उन्नताः भवन्ति। वाल्मीकि, कालिदासः, व्यासः संस्कृतभाषायां ग्रन्थानि सन्ति। येषां कविता न केवलं भारते अपि तु विदेशे अपि प्रसिद्धा अस्ति। इयं भाषा कम्प्यूटर् यन्त्रस्य कृते अतीव उपयुक्ता। सम्प्रति विदेशेषु कम्प्यूटर् यन्त्र माध्यमेन पठनीय व्याकरणस्य संस्कृतभाषायाश्च भूयान् प्रसारः कृतो विद्यते। धातुरूपाणां शब्दरूपाणां च विमर्शः अनेन कम्प्यूटर् यन्त्र माध्यमेन साधूकर्तुं शक्यते इत्यामनन्ति पाश्चात्याः भाषावैज्ञानिकाः। यम भाषा मधुरा संक्षेप नियम केवलं कर्मकाण्डे भाषा विज्ञान वैज्ञानिक संस्कृत भाषा सर्वम् अति सम्यक् उत्तरं। मम द्वितीय प्रश्नं यत् संस्कृतभाषायाः महत्त्वं किम्? संस्कृतस्य साहित्यम् अति सुविशालं सारवैज्ञानिकं च अस्ति। संस्कृतभाषा अस्माकं देशस्य गौरवमस्ति। इयं विश्वस्य प्राचीनतमा भाषा अस्ति। मम द्वितीय प्रश्नं यत् संस्कृतभाषायाः यम भाषा मधुरा संक्षेप गुरुयुक्ता च विद्यते। अति सम्यक् उत्तरम्।
संस्कृतसप्ताहान्तर्गत अस्माकं विद्यालये विविधाः कार्यक्रमाः समायोजिताः। विद्यालये संस्कृतभाषया छात्रसंसदं समायोजनं कृतम्। छात्रसंसदि समवेताः छात्राः संस्कृतभाषया विचाराणाम् आदानं प्रदानं च कृतवन्तः। संस्कृतम् आश्रित्य छात्रैः सम्भाषणं विहितं। तदर्थम् अनेके धन्यवादाः।